श्रीहनुमते नमः। कति वादनं भवति इदानीं? पादोनचतुर्वादनं जातम्। अधुना कः समयः जातः? मम घटिकायां पादोनपञ्चवादनं भवति। इदानीं कति वादनं भवति? इदानीं पादोनखड्वादनं भवति। सम्प्रति कति वादनं जातम्? पादोनसप्तवादनं जातम्। अधुना भवतः घटिकायां कः समयः अस्ति? साम्प्रतं तु पादोनअष्टवादनम् अस्ति। पश्य, तस्यां भित्तिघटिकायां कति वादनं भवति? इदानीं भित्तिघटिकायां पादोननववादनं भवति। तव घटिकायाम् अधुना कति वादनं भवति? अधुना पादोनदशवादनं भवति। सम्प्रति कति वादनं जातम्? सम्प्रति पादोनएकादशवादनं जातम्। इदानीं कति वादनं भवति? इदानीं पादोनद्वादशवादनं भवति। साम्प्रतं कः समयः अस्ति? मम घटिकायां पादोनएकवादनं भवति। पश्यतु, भवत्याः घटिकायां कति वादनं भवति? साम्प्रतं तु पादोनद्विवादनम् अस्ति। पश्य, कः समयः भवति? पादोनत्रिवादनं भवति इदानीम्। सः प्रातः पादोनअष्टवादने भोजनं करोति। जयतु संस्कृतं, जयतु भारतम्।